स्वामी समर्थ जय जय स्वामी समर्थ नमस्कार मंडळी मी प्रदीप कुलकर्णी पितृदोष निवारक पितृमंत्र आपल्या पित्रांना शांती मिळण्याकरता संतुष्टी मिळण्याकरिता पितृपक्षामध्ये आपल्याला त्यांची काही विशेष सेवा करायची आहे पितृपक्षामध्ये या अत्यंत प्रभावी पितृमंत्राचं जास्तीत जास्त पठन श्रवण आपण करावं यामुळं आपले पित्र संतुष्ट होतात आणि आपोआपच पितृदोष कमी होण्यास मदत होते तेव्हा सर्वांनी पितृपक्षामध्ये दररोज पितृमंत्राचं शक्य होईल तितकं पठण अवश्य करावं होम दवताभ्य पितृ्यश महायोगिभ्य नमस्वाहाय स्वधाय नित्यमेव नमो नम ओम देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्येव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यपितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्येव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यपितृभ्यश्च महायोगिभ्येव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यपितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यपितृभ्यश्च महायोगिभ्येव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्येव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः ॐ देवताभ्यः पितृभ्यश्च महायु